नमस्सर्वेभ्यः। सारस्वत ग्रंथाध्ययनमाला इति या इयम् अस्माकं कार्यशाला प्रचलति तस्याः द्वितीये कुसुमे मानमेयोदय ग्रन्थस्य मानभागः पाठ्यमानः वर्तते। तत्र एतावता अर्थापत्तिप्रमाणान्तः भागः पाठितः। अधुना अनुपलब्धिपरिच्छेदस्य पाठः आरभ्यते। तञ्च परिच्छेदं पाठयितुम् उपस्थिताः पुष्कराचार्याः। एते अस्माकं वेदविज्ञानगुरुकुलस्य छात्रचराः सन्ति। इमे महेश्वरन्नाचार्याणाम् अन्तिके वेदान्तशास्त्रं पठन्तः सन्ति। सम्प्रति च कालिकट् आदर्शसंस्कृतविद्यापीठे वेदान्तशास्त्रम् अध्यापयन्तः सन्ति। तानहं वेदविज्ञानगुरुकुलपक्षतः, वेदविज्ञानशोधसंस्थानपक्षतः एवं कर्नाटक संस्कृत विश्वविद्यालय पक्षतः च स्वागतीकरोमि। एवमेव अस्मान् बोधयन्तु इति च प्रार्थयामि। आरम्भं कुर्मः। श्री गुरुभ्यो नमः। आचार्य मतपाथोधौ बालानपि निनीशतां धीमतां कोपि गोपालपोतः पोत इवास्तुनः। अद्यारभ्य अनुपलब्धि परिच्छेदस्य पाठः प्रचलति। एतावत्पर्यन्तम् अस्माभिः पञ्चानां प्रमाणानां स्वरूपम् अवगतम् अस्ति। इदं तु षष्ठं प्रमाणम् इति दर्शनशास्त्रे प्रसिद्धिः वर्तते। षष्ठं प्रमाणं किम् इत्युक्ते अनुपलब्धिप्रमाणम् इति उच्यते। पश्यन्तु, नैयायिकैस्तावत् चत्वारि प्रमाणानि अङ्गीक्रियन्ते। पूर्वोत्तरमीमांसकैः तत्रापि भाट्टमीमांसकैः वेदान्तिभिश्च षट् प्रमाणानि अङ्गीक्रियन्ते इति स्थितिः। प्राभाकरमीमांसकैस्तु पञ्चैव प्रमाणानि अङ्गीक्रियन्ते इति भेदः प्रथमतः अवगन्तव्यः। मीमांसकाः षट् प्रमाणानि अङ्गीकुर्वन्ति इत्यस्य कः आशयः? भाट्टमीमांसकाः षट् प्रमाणानि अङ्गीकुर्वन्ति इति आशयः। प्राभाकरास्तु पञ्चैव प्रमाणानि अङ्गीकुर्वन्ति इति भेदः प्रथमतः अस्माभिः ज्ञातव्यः अस्ति। किञ्च अनुपलब्धिप्रमाणम् इत्यस्य कः अर्थः इत्यपि विविच्य ज्ञातव्यम्। प्रमाणं नाम प्रमाकरणम् इति तु अस्माभिः ज्ञायते। तर्हि अनेन अनुपलब्धिप्रमाणेन काचित् प्रमा उत्पाद्यते इत्यपि सम्यक्। किन्तु अत्र विशेषः अस्ति। कः विशेषः इत्युक्ते अभावः प्रमाणं भवति, प्रमेयः अपि अभावः भवति। पश्यन्तु, अत्र किञ्चित् अवधानम् अपेक्षितं। प्रमाणम् अपि अभावात्मकं वर्तते, प्रमेयम् अपि अभावात्मकं वर्तते। उदाहरणम् उक्त्वा इदं स्पष्टीकरोमि अहम्। मम पुरतः भूतलं वर्तते। भूतले घटो नास्ति इति वस्तुस्थितिः। इदानीं मया घटाभावः ज्ञातव्यः अस्ति। घटाभावविषयकं प्रमात्मकं ज्ञानं मम अपेक्षितम् अस्ति। तत्र किं प्रमाणम् इति जिज्ञासा। केन प्रमाणेन भूतले घटो नास्ति इति अहं ज्ञातुं शक्नोमि इत्युक्ते इमम् एव प्रश्नं तार्किकाणां सविधे पृच्छन्तु भवन्तः। तार्किकाः वदेयुः प्रत्यक्षप्रमाणेन अवगम्यते इह घटो नास्ति इति। पश्यन्तु, तार्किकाणां मते प्रत्यक्षप्रमाणेन अभावः गृह्यते।
इदानीं प्रत्यक्षप्रमाणेन इति यदा अहं व्यवहरामि तदानीं मनसि किं भवेत्? इन्द्रियेण। तत्र विवेकः अपेक्षितः। प्रमायाः अपि नाम प्रत्यक्षम् इति, प्रमाणस्य अपि नाम प्रत्यक्षम् इति। तर्हि यदा प्रमाणपरत्वेन मया प्रत्यक्षशब्दः प्रयुज्यते तदानीं तस्य शब्दस्य इन्द्रियम् इत्यर्थः। तर्हि तार्किकाः मन्यन्ते इन्द्रियेण घटाभावो गृह्यते। इन्द्रियस्य घटाभावेन सह कश्चित् सन्निकर्षो वर्तते, यथा घटेन सह इन्द्रियस्य संयोग सन्निकर्षः वर्तते, अयं घटः इति ज्ञानं जायते। घटगत रूपेण सह कश्चित् सन्निकर्षो वर्तते, संयुक्त समवायः, तदानीं घटीयं रक्तरूपम् अस्माभिः प्रत्यक्षेण इन्द्रियेण ज्ञातुं शक्यते। तद्वत् तार्किकाः किं वदन्ति इत्युक्ते पुरतः विद्यमाने भूतले कश्चित् घटाभावो वर्तते, तेन सह इन्द्रियस्य सन्निकर्षो भवति, अतः इन्द्रियसन्निकर्षजन्यम् इदं ज्ञानं भूतले घटो नास्ति इत्याकारकं ज्ञानम्, अतः इन्द्रियेण एव अभावो गृह्यते इति तार्किकाः वदन्ति। पश्यन्तु, मीमांसकैस्तु एतादृशस्थले इन्द्रियेण अभावः गृह्यते इति न स्वीक्रियते, किन्तु किं क्रियते? अनुपलब्धि प्रमाणेन अभावो गृह्यते इति उच्यते। अत्र सम्यक् विवेकः अपेक्षितः। नैयायिकानां तार्किकाणां मते अपि अनुपलब्धिः अपेक्षिता, इन्द्रियञ्च अपेक्षितम्। मीमांसकानां मते अपि, भाट्टमीमांसकानां मते अपि अभावस्य ज्ञानार्थम् अनुपलब्धिः अपेक्षिता, इन्द्रियञ्च अपेक्षितम्। किन्तु विमतिः कुत्र अस्ति? तार्किकमीमांसकयोः कस्मिन् अंशे मतभेदः अस्ति इति सम्यक् ज्ञातव्यम्। उभाभ्यामपि इन्द्रियस्य अनुपलब्धेश्च अपेक्षा अस्ति इत्येव उच्यते, किन्तु वैमत्यं कस्मिन् अंशे? इन्द्रियं करणं वा अनुपलब्धिः करणं वा इत्यत्रैव विवादः अस्ति द्वयोः इति आदौ इदं किञ्चित् ज्ञातव्यमस्ति। इतः परम् अनुपलब्धिः नाम का इति मया उच्यते। उपलब्धिः नाम ज्ञानम्। मया चक्षुषा घटः उपलभ्यते इति व्यवहारः अस्ति। इदानीं चक्षुषा घटः उपलभ्यते इत्यस्य कः अर्थः? चक्षुषा घटः ज्ञायते इत्यर्थः। तर्हि उपलब्धिः नाम ज्ञानम्। कदाचित् केषुचित् पुस्तकेषु उपलब्धिः प्राप्तिः इति वर्णनम् अस्ति, किन्तु चक्षुषा घटः प्राप्यते इत्यस्यापि चक्षुषा घटः ज्ञायते इत्येव अर्थः। तथा च उपलब्धिः इत्यस्य ज्ञानम् इत्यर्थः। पश्यन्तु, दार्शनिकानां व्यवहारं पश्यन्तु। घटः उपलभ्यते, यद्यत्र घटः स्यात् तर्हि उपलभ्येत इत्युक्ते ज्ञायेत इत्येव आशयः अस्ति। तथा च उपलब्धिः नाम ज्ञानम्, अनुपलब्धिः नाम उपलब्धेः अभावः, उपलम्भस्य अभावः, ज्ञानस्य अभावः, ज्ञानाभावः इति यावत्। ज्ञानाभावः प्रमाणम् इति अस्माभिः व्यवह्रियते। इदानीं पश्यन्तु, प्रमाणम् अपि अभावात्मकम् इत्यस्य मदुक्तस्य वाक्यस्य अर्थं स्फुटीकुर्वन्नस्मि अहम्। अत्र अभावः यदा प्रमेयः अस्ति तदानीं प्रमाणं किम् इति जिज्ञासायाम् अभावात्मकम् एव प्रमाणं स्वीक्रियते। ज्ञानाभावः प्रकृते प्रमाणम् अस्तु। प्रमेयं किम्? अनेन उपलम्भाभावेन अनया अनुपलब्ध्या किं गृह्यते? घटस्य अभावो गृह्यते। तर्हि प्रमेयोऽप्यभावात्मकः, प्रमाणम् अपि अभावात्मकम् इति प्रथमतः ज्ञातव्यमस्ति। एकं स्थलं पश्यामः। घटोपलम्भः यत्र न भवति, कस्मिंश्चित् भूतले घटो नास्ति इति मन्यताम्। तत्र सम्यक् दृष्ट्वा घटोऽस्ति वा इति कश्चित् पृच्छति।
अस्माभिः सम्यक् सूक्ष्मेक्षिकया दृश्यते, घटः न उपलभ्यते, तर्हि घटोपलब्धेः अभावो वर्तते। इत्युक्ते घटज्ञानं न उत्पद्यते इत्यर्थः, घटज्ञानस्य अभावो वर्तते। तर्हि तादृशस्थले घटोपलम्भ अभावः वर्तते किल, घट अनुपलब्धिः अस्ति किल, इयम् अनुपलब्धिः प्रमाणं, घटोपलम्भस्य अभावः प्रमाणं, प्रमेयः कः, घटस्य अभावः, घट अनुपलब्ध्या घटाभावो गृह्यते। यदि भूतले घटः अभविष्यत् तर्हि दृश्येत, किन्तु न दृश्यते, घटोपलब्धिर्नास्ति। तर्हि घटोपलब्धिर्नास्ति, घटोपलम्भाभावो वर्तते, घट अनुपलब्धिः वर्तते, इयं घटानुपलब्धिः किं करोति, घटाभावं विषयीकरोति इति आशयः अस्ति अस्माकम्। इन्द्रियमपेक्षितं न वा इति एका चर्चा अस्ति अस्मिन् विषये, किन्तु पश्चात् ग्रन्थे एव सः भागः आगच्छति इति कृत्वा अधुना न वदामि। अधुना अस्माभिः इदमेव ज्ञातव्यम् अस्ति, घटोपलम्भ अभावेन घटाभावः प्रमीयते, अनुपलब्धि प्रमाणेन अभावो गृह्यते इत्यस्य आशयः एतावान् अस्माभिः ज्ञातव्यः। किञ्च घटोपलम्भः नास्ति इत्येतावता घटो नास्ति इति ज्ञातुं न शक्यते। घटः न उपलभ्यते तावता घटो नास्ति इति न मन्तव्यम्। किञ्चित् एकं सोपानम् अग्रे गच्छन्नस्मि अहम्, एतावता मया किम् उक्तं, घटः न उपलभ्यते तस्मात् घटो नास्ति इति अवगन्तुं शक्यते इति मया उक्तं, किन्तु इतोपि तत्र विचारणीयम् अस्ति। पश्यन्तु, मम पुरतः किञ्चित् भूतलं वर्तते, तत्र घटः अस्ति इति चिन्तयन्तु। अहं यदि चक्षुः निमील्य उपविशामि, चक्षुषः निमीलनं करोमि, तदानीं मया घटः उपलभ्यते वा? न उपलभ्यते। तर्हि निमीलितेन चक्षुषा घटो न गृह्यते, घटः न उपलभ्यते। तर्हि घटस्य अनुपलब्धिः अस्ति, घट उपलम्भस्य अभावः अस्ति। तर्हि घटानुपलम्भः वर्तते, घटानुपलब्धिः अस्ति, तावता घटो नास्ति इति निश्चयः कर्तुं शक्यते वा? यदि तादृशः निश्चयः स्यात् तर्हि सः निश्चयः प्रमा भवति वा? न भवति। अतः किञ्चित् ज्ञातव्यं, घटानुपलब्धिः अस्ति इत्येतावता घटो नास्ति इति न निश्चेतुं शक्यते, किन्तु योग्यानुपलब्धिरपेक्षिता। प्रायः येषां वेदांत परिभाषादि ग्रंथ परिचयः अस्ति तैः इदं पदं प्रथम बहुवारं श्रुतं स्यात्। केवलम् अनुपलब्धिः प्रमाणं न, योग्यानुपलब्धिः अपेक्षिता। योग्यानुपलब्धिरस्ति चेत् अभावः ग्रहीतुं शक्यते। यदा अहं चक्षुषः निमीलनं करोमि तदानीं घटस्य अनुपलब्धिः अस्ति, किन्तु तावता घटाभावः निश्चेतुं न शक्यते। घटो न उपलभ्यते तस्मात् नास्ति इति तादृशस्थले न वक्तव्यम्। तर्हि यत्र योग्यानुपलब्धिरस्ति, यत्र योग्यानुपलब्धिरस्ति तत्रैव तदानीमेव तेनैव प्रमाणेन योग्यानुपलब्धिरूप प्रमाणेन एव घटस्य अभावः अस्माभिः प्रमातुं शक्यते इति स्थितिः। इदानीं योग्यता नाम का इति एकः विचारः कर्तव्यः। किन्तु तत् प्राक् का नाम योग्यता इति कथनात् प्राक् प्रथमां कारिकाम् अस्य परिच्छेदस्य पठामः। अहम् एतावत् दीर्घम् उपन्यासं किमर्थं कृतवान् इत्युक्ते, एतैः ग्रन्थकारैः साक्षात् योग्यानुपलब्धिः प्रमाणम् इति प्रतिज्ञां कृत्वा एव परिच्छेदस्य आरम्भः कृतः अस्ति। अतः उपोद्घातरूपेण किञ्चित् वक्तव्यम् इति मत्वा मया आदौ एतावान् उपन्यासः कृतः। पश्यन्तु, इदानीं प्रायः किं विवक्षितम् अस्ति, कन्सेप्ट् कीदृशम् अस्ति इति कदाचित् स्पष्टं स्यात् इति भावयामि। किम् अत्र ज्ञातव्यमस्ति? प्रमाणम् अपि अभावात्मकं वर्तते, प्रमेयम् अपि अभावात्मकं वर्तते। घटस्य अनुपलब्धिः अस्ति, तेन प्रमाणेन घटस्य अभावः प्रमातुं शक्यते।
किंच तत्र इदं ज्ञातव्यं घटानुपलब्धिरस्ति इत्येतावता घटस्य अभावः न प्रमातुं शक्यते, घटस्य योग्यानुपलब्धिरस्ति न वा इत्यपि ज्ञातव्यम्। का नाम योग्यता इति तु अग्रे अस्माभिः चिन्त्यते। तत्प्राक् प्रथमायाः कारिकायाः समन्वयं वयं प्रथमतः कुर्मः। पश्यन्तु, अथोपलम्भयोग्यत्वे सति अपि अनुपलम्भनम् अभावाख्यं प्रमाणं स्यात् अभावस्य अवबोधकम्। अभावस्य अवबोधकं प्रमाणं किम् इति प्रश्नः। अभावस्य अवबोधकं प्रमाणम् अभावाख्यं प्रमाणम्। इदमपि एकं स्मर्तव्यं। मीमांसकानां कीदृशः व्यवहारः अस्ति? षष्ठं प्रमाणम् अनुपलब्धि इति उच्यते, अथवा अभावाख्यं प्रमाणम् इत्यपि व्यवहारः अस्ति। तथा हि शाबर भाष्ये प्रथमे पादे एव धर्मे किं मानम् इति कश्चित् विचारः अस्ति। न तावत् प्रत्यक्षं नाप्यनुमानं न वा अर्थापत्तिः नापि अभावः इति व्यवहृतमस्ति। तर्हि अस्य प्रमाणस्यापि अभावप्रमाणम् इति नाम। किमर्थमस्य अभावः इति नाम इत्युक्ते उपलब्धेरभावः खलु अत्र प्रमाणम्। तर्हि प्रमाणम् अपि अभावात्मकं, प्रमेयम् अपि अभावात्मकम् इति अत एव मया प्रथमतः उक्तम्। अभावाख्यं प्रमाणम् इत्युक्ते अनुपलब्धिप्रमाणम्। अस्य प्रमाणस्य आख्या संज्ञा नाम अन्यत् नाम किं वर्तते? अभावः। अभावः आख्या संज्ञा यस्य प्रमाणस्य तत्प्रमाणम् अभावाख्यं प्रमाणम्। इदं प्रमाणं किं करोति? अभावस्य अवबोधकम् अभावं गृह्णाति, अभावं विषयीकरोति, अभावम् अवगाहते। अभावाख्यं प्रमाणं स्यात् अभावस्य अवबोधकम्। किन्तु अस्य प्रमाणस्य स्वरूपं किम्? उपलम्भ योग्यत्वे सत्यप्यनुपलम्भनम्। इदमेव प्रमाणस्य स्वरूपम् उच्यते अत्र। योग्यानुपलब्धिः प्रमाणम् इति खलु। उपलब्धुं योग्यता अस्ति चेदपि न उपलभ्यते, तदानीं सा अनुपलब्धिः एव प्रमाणम् इत्युच्यते। उपलम्भ योग्यत्वे सत्यपि अनुपलम्भनम्। पश्यतु, पुरतः भूतले घटो नास्ति इति वस्तुस्थितिः। इदानीं मया घटः न उपलभ्यते, किन्तु तत्र उपलब्धि यदि तत्र घटः स्यात् तर्हि अवश्यम् उपलभ्येत इति तत्र आपादयितुं शक्यते। यद्यत्र घटः स्यात् तर्हि अवश्यम् उपलभ्येत इति यत्र आपादयितुं शक्यते, तत्रैव घटस्य अनुपलब्धिः योग्यानुपलब्धिर्भवति। उपलम्भ योग्यत्वे सत्यप्यनुपलम्भनं यत्, अनुपलम्भनम् इत्युक्ते उपलब्ध्यभावः, उपलम्भस्य अभावः अनुपलब्धिः। उपलम्भ योग्यत्वे सत्यप्यनुपलम्भनं यत् अभावाख्यं तत्प्रमाणम्। तेन प्रमाणेन किं विषयीक्रियते? अभावो विषयीक्रियते। सम्यक्। अथ इत्युक्ते अर्थापत्ति प्रमाण निरूपणानन्तरम् अभावाख्यं प्रमाणं मया निरूपणीयमस्ति। किं तत्प्रमाणं? प्रमाणस्य स्वरूपं किम्? उपलम्भ योग्यत्वे सत्यप्यनुपलम्भनम् अभावाख्यं प्रमाणम्। इदं प्रमाणं किं करोति? अभावस्य अवबोधकम्। सम्यक्। तर्हि करणम् अपि अभावात्मकम्, प्रमा विषयः अपि प्रमेयम् अपि अभावात्मकम् इति ज्ञातव्यम्। तदर्थम् एव अग्रे उक्तम् अत्र हि अनुपलम्भः करणम्। अत्र अभाव विषयकं प्रमात्मकं ज्ञानं यत् जायते तद् ज्ञानं कार्यं वर्तते। तत्प्रति करणं किम्? असाधारणं कारणं किम्? अनुपलम्भः करणम्। तस्य च ज्ञानाभावरूपत्वात् अभावः प्रमाणम् इत्युच्यते। अस्य प्रमाणस्य अभावः इति नाम किमर्थमागतम्? यतो हि ज्ञानाभावरूपं किल इदं प्रमाणम्। अनुपलब्धिः, उपलब्धेरभावः, उपलम्भस्य अभावः। तर्हि ज्ञानाभावरूपत्वात् अभावः इति अस्य प्रमाणस्य नाम आगतम्। इदानीं पूर्वोक्तरीत्या का नाम योग्यता इति सम्यक् ज्ञातव्यम्। पश्यन्तु, सरलया भाषया वक्तव्यं चेत् यत्र प्रतियोगिनः आपादनं कर्तुं शक्यते तादृशस्थले यदि प्रतियोगी न उपलभ्यते
तर्हि योग्यानुपलब्धिः अस्ति इत्यभिप्रायः। प्रतियोगी इत्युक्ते यस्य अभावः उच्यते सः प्रतियोगी। घटस्य अभावः उच्यते चेत् घटः प्रतियोगी, पटस्य अभावः उच्यते चेत् पटः प्रतियोगी इति स्थितिः। इदानीं पश्यन्तु, यदि पुरतः विद्यमाने भूतले घटः स्यात् तर्हि उपलभ्येत घटः इति प्रतियोगी। प्रतियोगिनः उपलब्धिः यत्र आपादयितुं शक्यते तादृशस्थले यदि घटः न उपलभ्यते तर्हि घटाभावः प्रमातुं शक्यते इति स्थितिः। अत्यन्तं सरलः विचारः अस्ति। इदं तु मया उच्यमानं तार्किकरीत्या अथवा वेदान्तरीत्या इति चिन्तयन्तु। एतदपेक्षया सारल्येन मीमांसकैः अत्र ग्रन्थकारैः उक्तमस्ति। मया किमुक्तं तत् स्मरन्तु, तदानीं योग्यता का इति स्पष्टं भवति। यत्र प्रतियोगिनः उपलब्धिः आपादयितुं शक्यते, यद्यत्र घटः स्यात् तर्हि उपलभ्येत, न उपलभ्यते तस्मान् नास्ति इति यत्र वक्तुं शक्यते तत्रैव अभावः अनुपलब्धिगम्यः इति ज्ञातव्यं। पश्यन्तु, घटपटादिस्थले इदानीम् एकः प्रकोष्ठः वर्तते। तस्मिन् प्रकोष्ठे सम्यक् आलोकः वर्तते, प्रकाशः वर्तते। घटस्तु सूक्ष्मो नास्ति, अत्यन्तं मध्ये वर्तते, कुत्रचित् कोणे नास्ति, किमपि आच्छादकं नास्ति, मम चक्षुः सम्यक् वर्तते, स्फीतालोकमध्यवर्ती घटः वर्तते, मनः प्रणिधानं वर्तते। तादृशस्थले अहं पश्यामि चेत् घटः ज्ञातुं शक्यते, घटः अस्ति, इह भूतले घटो अस्ति इति अवगन्तुं शक्यते। किन्तु तादृशे एव प्रकोष्ठे घटो नास्ति, अन्यत् सर्वं कारणं वर्तते। घटविषयकं प्रत्यक्षं ज्ञानं जनयितुं या या कारणसामग्री अपेक्षिता सा सर्वापि अस्ति, विषयो नास्ति। केवलं विषयो नास्ति इति कृत्वा विषयेन्द्रिय सन्निकर्षोऽपि नास्ति, विषयो नास्ति इति कृत्वा विषयनिष्ठं रूपं नास्ति, विषयो नास्ति इति कृत्वा विषयनिष्ठं महत्त्वं नास्ति। इदं सर्वं प्रत्यक्ष सामग्र्याम् अन्तर्भवति इति कृत्वा मया उच्यमानमस्ति। घटविषयकं प्रत्यक्ष ज्ञानं जननीयं चेत् घटः प्रथमतः अपेक्षितः, तत्र घटेन्द्रिय सन्निकर्षः अपेक्षितः, घटे उद्भूतरूपम् अपेक्षितं, घटे महत्त्वम् अपेक्षितम्। इदं चतुष्टयं विषयो वा विषयाधीनं वा यद्यद् वर्तते तदपि कारणसामग्र्यामस्ति। घटविषयक प्रत्यक्ष ज्ञान जननानुकूला या सामग्री वर्तते तत्र इदं सर्वं प्रविशति। किन्तु तदेव केवलं नास्ति, अन्या सर्वापि सामग्री अस्ति। इत्युक्ते आलोकः वर्तते, मनः प्रणिधानं वर्तते, अन्यद् यद्यदपेक्षितं प्रत्यक्षज्ञानजननार्थं तत्सर्वम् अस्ति। तथापि घटः यदि न उपलभ्यते तर्हि तत्र किं कारणं? घटो नास्ति इति कृत्वा न उपलभ्यते। पश्यन्तु, तस्मिन् प्रकोष्ठे अन्धकारः स्यात् इति चिन्तयन्तु। कश्चित् प्रकोष्ठः वर्तते, तस्मिन् प्रकोष्ठे घटोऽप्यस्ति किन्तु अन्धकारः अस्ति। तादृशस्थले अहम् एतादृशम् आपादनं कर्तुं शक्नोमि वा? यद्यत्र घटः स्यात् तर्हि उपलभ्येत इति आपादनं तादृशस्थले कर्तुं न शक्यते। किमर्थं कर्तुं न शक्यते इत्युक्ते तत्र प्रत्यक्षज्ञानसामग्र्यां यः आलोकः वर्तते सः नास्ति। आलोकसंयोगः, आलोकसम्बन्धोऽप्यपेक्षितः खलु। आलोको नास्ति चेत् कथं घटः दृश्येत? अंधकारः यस्मिन् प्रकोष्ठे वर्तते तस्मिन् प्रकोष्ठे मया घटः स्थापितः, किन्तु चक्षुषा घटः न उपलभ्यते, तर्हि घट अनुपलब्धिरस्ति। तावता घटाभावः निश्चेतुं शक्यते वा? न निश्चेतुं शक्यते। किमर्थं? सा उपलब्धिः योग्यानुपलब्धिर्नास्ति। अतः योग्यानुपलब्धिरपेक्षिता। योग्यानुपलब्धिः कदा भवति? यत्र एतादृशम् आपादनं कर्तुं शक्यते। कीदृशम् आपादनं? यद्यत्र घटः स्यात् तर्हि उपलभ्येत इति आपादनं प्रकृतस्थले कर्तुं शक्यते वा? न कर्तुं शक्यते। अतः एतादृशी घटानुपलब्धिः घटाभावं न प्रमापयितुम् अर्हति इति स्थितिः। तर्हि का नाम योग्यता? अनुपलब्धौ योग्यता अपेक्षिता, सा का इति सम्यक् ज्ञातव्यं। तदर्थम् अग्रिमा कारिका अस्ति, कारिकां पठित्वा अर्थं वदिष्यामि। तत्र च विषयं तदधीनांश्च सन्निकर्षादिकान् विना उपलम्भस्य सामग्री संपत्तिः खलु योग्यता। इदम् अत्यन्तं सरलया भाषया ग्रन्थकारैः निरूपितमस्ति। अनुपलब्धिः योग्या कदा भवति?
इति ज्ञातव्यं वा? का नाम योग्यता इत्युक्ते सकलसामग्री वर्तते इति झटिति न वक्तव्यं, यतोहि सामग्र्यां विषयोऽपि प्रविष्टः अस्ति। इत्युक्ते घटविषयक प्रत्यक्षज्ञानं जननीयं चेत् का सामग्री अपेक्षिता इत्युक्ते घटोऽपि तत्र कारणं, घटेन सह इन्द्रियसन्निकर्षोऽप्यपेक्षितः, घटे उद्भूतरूपम् अपि अपेक्षितं, घटे महत्त्वम् अपि अपेक्षितं। तर्हि इदं सर्वम् अप्यपेक्षितमस्ति। अतः सकलसामग्री वर्तते तथापि घटो न ज्ञायते इति न वक्तव्यं। सकलसामग्री वर्तते चेत् घटः ज्ञायेत एव। तर्हि सकल सामग्री वर्तते किन्तु इदं नास्ति। किं नास्ति? विषयो नास्ति, विषयाधीनं यत् अन्यद् वर्तते तदपि नास्ति। तद् विना अन्या सर्वापि सामग्री वर्तते इति सकल सामग्री संपत्तिः या वर्तते सा योग्यता। पश्यन्तु, विषयं तदधीनांश्च सन्निकर्षादीन् विना अन्या सर्वापि घटोपलम्भ सामग्री वर्तते चेत् योग्यता वर्तते। सा योग्यता ज्ञातव्या। योग्यता वर्तते चेत् न पर्याप्तं, योग्यता ज्ञानमप्यपेक्षितम् इति अचिरादेव ग्रन्थकाराः वर्णयिष्यन्ति। पश्यामः, विषयं तदधीनांश्च सन्निकर्षादिकान् विना उपलम्भस्य सामग्री संपत्तिः। पश्यन्तु, सरलया भाषया वदामि, उपलम्भस्य काचित् सामग्री अस्ति। सामग्री इत्युक्ते कारणसमूहः। बहूनि कारणानि तत्र प्रविष्टानि सन्ति। तर्हि सकल सामग्री वर्तते तथापि घटो न ज्ञायते इति झटिति न व्यवहर्तव्यं, यतोहि सामग्र्यां विषयोऽपि प्रविष्टः। तर्हि सकल सामग्री अस्ति इत्यस्य विषयोऽपि अस्ति, विषयेन्द्रियसन्निकर्षोऽपि अस्ति इति अर्थो भविष्यति। अतः किं वक्तव्यं? विषयं विना विषयाधीनानि यानि कारणानि तानि विना, इत्युक्ते इन्द्रियसन्निकर्षो वा, घटगतं रूपं वा, घटगतं महत्त्वं वा, एते सर्वेपि कारणत्वेन अभिमताः पदार्थाः विषयाधीनाः सन्ति। तान् विना अन्या सर्वापि सामग्री वर्तते, सामग्री संपत्तिः वर्तते, इयमेव योग्यता। तादृशस्थले पश्यन्तु, अन्धकारः यत्र वर्तते तत्र सामग्री पूर्णा नास्ति, तर्हि तत्र या घटानुपलब्धिः सा योग्यता, सा योग्यानुपलब्धिः इति वक्तुं न शक्यते, यतोहि आलोकोऽप्यपेक्षितः। घटोपलम्भ सामग्र्यां प्रकाशः अपि प्रविष्टः वर्तते किल। तर्हि अन्धकारः अस्ति चेत् तत्र सामग्री नास्ति इति स्थितिः। अतः तादृशस्थले घटाभावः अनुपलब्धिप्रमाणेन न ग्रहीतुं शक्यते इति स्थितिः। विषयं तदधीनांश्च सन्निकर्षादिकान् विना उपलम्भस्य सामग्री संपत्तिः खलु योग्यता इति एकं जातम्। अन्यदपि ज्ञातव्यमस्ति। इदानीं योग्यानुपलब्धिः करणम् इति अस्माभिः उक्तं। तत्र अंशद्वयं वर्तते, योग्यता वर्तते, अनुपलब्धिः वर्तते। अनुपलब्धौ योग्यता अपेक्षिता इति स्थितिः। सा योग्यता का इति एतावत्पर्यन्तं निरूपितं, किन्तु इतोप्येकः अंशः सम्यक् ज्ञातव्यः। अंशद्वयं खलु, योग्यता अनुपलब्धिः। तत्र योग्यता ज्ञातव्या, अनुपलब्धिस्तु न ज्ञातव्या इति स्थितिः। पश्यन्तु, ज्ञातं सत्कारणं स्वरूपेण कारणम् इति विभागः वर्तते शास्त्रीयग्रन्थेषु। तदा तदा इदं निरूप्यते। अहम् उदाहरणार्थं किञ्चित् निरूपयामि, यद्यपि तत् अत्यन्तम् उत्कृष्टम् उदाहरणं नास्ति, तथापि वदामि। सर्पः भयस्य कारणम् इति कश्चित् वदति। सर्पः भयस्य कारणम् इति कश्चित् वदति। सर्पः स्वरूपेण कारणं वा, सर्पः ज्ञातः सन् कारणं वा इति एकः विचारः। सर्पः स्वरूपेण भयस्य कारणम् इति कथनस्य कोऽभिप्रायः? सर्पः अस्ति चेत् भयं भवति। इदानीं पश्यन्तु, सर्पः अस्ति चेत् भयं भवति वा? सम्यक् विचिन्त्य वक्तव्यम्। अहं कस्मिंश्चित् आसन्दे उपविष्टः अस्मि इति चिन्तयन्तु। आसन्दस्य अधः कश्चित् सर्पः अस्ति। सर्पः अस्ति, अहं तु न पश्यामि सर्पं, यतोहि मम सन्निकर्षः लैपटॉप मध्ये वर्तते, अधः वर्तते सर्पः। तर्हि सर्पः अस्ति, मम भयं भवति वा? तर्हि सर्पः अस्ति इत्येतावता भयं भवति वा? न भवति। तर्हि सर्पः स्वरूपेण भयस्य कारणं वा? न। किन्तु सर्पः ज्ञातः सन् भयस्य कारणम्। सर्पः यदि मया ज्ञायते तर्हि भयं भवति। तर्हि भयस्य कारणं किं? सर्पः।
अस्तु सर्पः स्वरूपेण कारणं वा ज्ञातः सन् कारणं वा इत्युक्ते सर्पः ज्ञातः सन् भयस्य कारणम् इति उच्यते। इदम् उदाहरणं मया किमर्थम् उक्तम् इत्युक्ते स्वरूपेण कारणं नाम किं ज्ञातः सन् कारणं नाम किम् इत्यस्य अर्थः मया वक्तव्यः, तदर्थम् उक्तम्। इदानीं योग्यानुपलब्धिः इत्यत्र योग्यता तु ज्ञाता सति अभावज्ञानं प्रति कारणम्, अनुपलब्धिस्तु स्वरूपेण कारणं। घटानुपलम्भः अस्ति चेत् पर्याप्तं, किन्तु घटानुपलम्भे या योग्यता सा तु ज्ञातव्या वर्तते। इदम् अत्यन्तम् इदानीं प्रतिज्ञा क्रियते, एतद् उदाहरणपुरस्सरं प्रतिपाद्यते अपि ग्रन्थकारेण। इदानीम् एतावदेव ज्ञातव्यं, योग्यता ज्ञातव्या, अनुपलम्भस्तु स्वरूपेण कारणं। योग्यता ज्ञाता सति अभावं बोधयति, अनुपलम्भः अनुपलब्धिः स्वरूपेण कारणम् इत्युक्ते अस्ति चेत् अभावबोधो भवति, तस्य ज्ञानं न अपेक्षितं। किमर्थम् इत्युक्ते इदानीम् अनुपलम्भस्य ज्ञानम् अपेक्षितम्। घटस्य अभावः ज्ञातव्यः चेत् घटानुपलम्भः अपेक्षितः। इदानीं घटानुपलम्भः मया ज्ञातव्यः इति चिन्तयन्तु। घटानुपलम्भः ज्ञातव्यः इत्युक्ते घट उपलम्भ अभावः मया ज्ञातव्यः, अयमप्यभावः खलु। अभावः ज्ञातव्यः चेत् किं प्रमाणम् अपेक्षितं? तद्विषयिणी तस्य अनुपलब्धिरपेक्षिता। अभावः केन प्रमाणेन ज्ञातुं शक्यते? अनुपलब्धिप्रमाणेन ज्ञातुं शक्यते। तर्हि घटानुपलम्भः मया ज्ञातव्यः चेत् अन्यः कश्चित् अनुपलम्भः ज्ञातव्यः, सोऽपि ज्ञातः सन् कारणम् इत्युक्ते अनवस्था एव स्यात्। अतः अत्र उच्यते घटानुपलम्भः अस्ति चेत् पर्याप्तं, किन्तु घटानुपलम्भे या योग्यता सा तु ज्ञातव्या वर्तते इति अग्रिमया कारिकया उच्यते। पश्यन्तु, प्राक्तनकारिकां पठित्वा अग्रिमां कारिकां पठामि, तेन सारल्यं भवति। विषयं तदधीनांश्च सन्निकर्षादिकान् विना उपलम्भस्य सामग्री संपत्तिः खलु योग्यता। सा च इत्युक्ते योग्यता च, सा च ज्ञाततया अभावज्ञानस्य सहकारिणी, अज्ञातः अनुपलम्भस्तु सत्तामात्रेण बोधकः। अभावस्य बोधकः अनुपलम्भः, किन्तु सः सत्तामात्रेण बोधकः इत्युक्ते अस्ति चेत् पर्याप्तं, तद्विषयकं ज्ञानं न अपेक्षितं। सर्पस्थले तथा नासीत्। सर्पः सत्तामात्रेण भयकारणं वा न, किन्तु ज्ञातः सन् भयकारणम् इति यथा, तद्वत् प्रकृते किं घटानुपलम्भः अज्ञातः सत्तामात्रेण अभावस्य बोधको भवति। योग्यता तथा न, योग्यता तु ज्ञातव्या वर्तते। सा च ज्ञाततया अभावज्ञानस्य सहकारिणी, अभावज्ञानं प्रति सहकारी कारणं भवति। अज्ञातः अनुपलम्भस्तु सत्तामात्रेण बोधकः इति जातम्। एतद्विषये एव गद्यरूपेण किञ्चित् वदन्ति। पश्यन्तु, उदाहरणमेव सरलं वर्तते। ततश्च विषयभूतं घटं तदधीनांश्च इन्द्रियसन्निकर्षादीन् विना यत् चक्षुरुन्मीलन आलोकसंपात मनःप्रणिधानादिकं घटोपलम्भ कारणं तत्सर्वम् इदानीमेव संजातम् इत्यवगमे सति तत्सहकृतः सन् घटानुपलम्भः घटाभावं बोधयति इत्येवं सर्वत्र द्रष्टव्यम्। सम्यक् जानन्तु, योग्यता ज्ञातव्या इत्यस्य उदाहरणं, योग्यता कथं ज्ञातव्या इति उच्यते। पश्यन्तु, अहम् अत्र उपविष्टः अस्मि। मम पृष्ठतः एका भित्तिः वर्तते। भित्तेः तस्मिन् पार्श्वे घटः अस्ति न वा इति कश्चित् मां पृच्छति। भित्तेः पृष्ठतः तस्मिन् पार्श्वे घटः अस्ति न वा इति कश्चित् मां पृच्छति। अहं किं कुर्याम्? तत्र एवं किञ्चित् कृत्वा तु न दृश्यते, भित्तिरेव दृश्यते, प्रतिबन्धः अस्ति। अतः द्वारम् उद्घाट्य तत्र गत्वा दृष्ट्वा वदामि घटो नास्ति इति। इदानीम् अत्र उपविश्यापि घटानुपलम्भस्तु अस्ति। तत्र गत्वा मया किमर्थं द्रष्टव्यम् इत्युक्ते योग्यता ज्ञातव्या खलु। पश्यन्तु, भित्तिः इति मास्तु, कुत्रचित् सूक्ष्मः पदार्थः दूरे वर्तते इति चिन्तयन्तु। वस्तुस्थितिः सा, सः पदार्थः तत्र अस्ति न वा इति कश्चित् मां पृच्छति। अहं सम्यक् तत्र
चक्षुषः रश्मीन् पातयामि। किमर्थं पातयामि इत्युक्ते सर्वापि इतर सामग्री वर्तते इति ज्ञातव्यं। योग्यतायाः अवगमः अपेक्षितः। अन्या सर्वापि सामग्री सम्पत्तिः, अन्य सर्वसामग्री सम्पत्तिः अत्र अस्ति इति ज्ञातव्यं। तदर्थम् अस्माभिः प्रयत्नः क्रियते। अन्यथा अत्र उपविश्य वक्तुं शक्यते खलु, घटोपलम्भः अस्ति, इदानीं तत्र भित्तेः पृष्ठतः घटः अस्ति न वा इति कश्चित् पृच्छति। घटः उपलभ्यते वा? न उपलभ्यते। तर्हि नास्ति इति वक्तुं शक्यते वा? न। यतोहि योग्यता ज्ञातव्या अस्ति मया। तदर्थं किम् अपेक्षितं? तत्र गत्वा चक्षुषा उन्मीलनं कर्तव्यं, सम्यक् मनः प्रणिधानं कर्तव्यं, श्रद्धया द्रष्टव्यं। सूक्ष्मः अंशः अस्ति चेत् तत्र आलोकादिकम् अपेक्षितम्। अतः विषयं तदधीन सन्निकर्षादिकं विना अन्या सर्वापि सामग्री तत्र वर्तते इति ज्ञातव्यं। सामग्री सम्पत्तिः खलु योग्यता। तर्हि सामग्री सम्पत्तिरस्ति इति मया ज्ञातव्यं। तदर्थं मया महान् प्रयासः क्रियते। इदं सर्वमस्ति, तथापि घटः न उपलभ्यते इत्यत्र किं कारणं स्यात्? घटो नास्ति इति कृत्वा न उपलभ्यते। तर्हि तादृशस्थले एव घटाभावः अनुपलब्धिप्रमाणगम्यः इति आशयः। पुनः पङ्क्तिं पठामि, सरलः विचारः अस्ति। ततश्च विषयभूतं घटं तदधीनांश्च इन्द्रियसन्निकर्षादीन् विना, आदिपदेन घटगतम् उद्भूतरूपं घटगतं महत्त्वम् एतद्वयं स्मर्तव्यं। सन्निकर्षादीन् विना यच्चक्षुरुन्मीलन आलोकसम्पात मनः प्रणिधानादिकं घटोपलम्भकारणं। पश्यतु, घटोपलम्भकारणं घटोपि, घटगतं रूपमपि, घटगतं महत्त्वमपि, घटेन्द्रियसन्निकर्षोऽपि, किन्तु तद्विना अन्यत् सर्वं घटोपलम्भकारणम् अस्ति, सामग्री सम्पत्तिः वर्तते इति ज्ञातव्यम् इति आशयः। चक्षुरुन्मीलन आलोकसम्पात मनः प्रणिधानादिकं घटोपलम्भकारणं तत्सर्वम् इदानीमेव सञ्जातम् इति अवगमे सति, सर्वापि तद्भिन्न सामग्री वर्तते इति अवगमे सति, इत्युक्ते योग्यता अवगमः जातः, तत् सहकृतः सन् घटानुपलम्भः घटाभावं बोधयति इत्येवं सर्वत्र द्रष्टव्यम् इति एकः नाम प्रक्रिया। घटानुपलम्भः घटस्य अभावं कथं बोधयति, योग्यता निश्चयः तत्र कथम् अपेक्षितः इति इदमेव श्लोकत्रयेण, प्रायः श्लोकद्वयेन वर्ण्यते। पश्यामः, अत्यन्तं सरलः अर्थः। योग्यतावगमार्थं हि सूक्ष्मार्थ अभाव वेदने सूक्ष्मबोधक नेत्रांशु सम्पातार्थं प्रयत्यते। सूक्ष्मं वस्तु अस्ति न वा इति कश्चित् मां पृच्छति। अहं सम्यक् दृष्ट्वा वदिष्यामि न वर्तते इति। तर्हि मया तत् सम्यक् दर्शनं, तत्र प्रयासः किमर्थं कृतः? योग्यतावगमार्थं कृतः। विषयं विना अन्या सर्वापि सामग्री वर्तते, सामग्री सम्पत्तिः योग्यता, सा योग्यता मया अवगन्तव्या खलु। तदर्थं मया इदं क्रियते। किं? सूक्ष्मबोधक नेत्रांशु सम्पातार्थं प्रयत्यते। किमर्थं प्रयत्यते? योग्यतावगमार्थं। सूक्ष्मस्य अर्थस्य अभावः मया ज्ञातव्यः। सूक्ष्मार्थ अभाव वेदने योग्यता अपेक्षिता। तदर्थम् अभावः ज्ञातव्यः इत्युक्ते योग्यानुपलब्धिः अपेक्षिता करणत्वेन। अनुपलब्धौ या योग्यता वर्तते सा मया ज्ञातव्या। योग्यता तु ज्ञाता सती कारणम्, अनुपलम्भस्तु सत्तामात्रेण बोधकः इति पूर्वोक्तरीत्या योग्यता अवगन्तव्या खलु। तदर्थम् इदं सर्वं क्रियते। किं क्रियते? सूक्ष्मबोधक नेत्रांशु सम्पातार्थं प्रयत्यते। प्रयत्नः किमर्थः? योग्यतावगमार्थः। किञ्च योग्यता तु ज्ञाता सति कारणमित्युक्तं किल। तत्र इतोपि एकः समीचीनः अंशः अस्ति। इदं प्रतिदिनम् अस्माकम् अनुभवविषयः। शास्त्रेण किमपि किमपि उच्यते, अस्माकं लोके अनुभवः एव नास्ति इति न। इतः परं यद् उदाहरणं दीयते तत् सर्वैः कदाचित् अस्माभिः अनुभूतं स्यात् इति अहं भावयामि। योग्यता ज्ञाता सति अभाववेदनं प्रति सहकारी कारणम् इत्युक्तं किल। तर्हि योग्यता ज्ञानम् अपेक्षितम्। योग्यता ज्ञानं यदि संशयात्मकं तर्हि अभावेपि संशयो भवति। योग्यता ज्ञानं यदि भ्रमात्मकं तर्हि अभावज्ञानमपि भ्रमात्मकं भविष्यति इत्येतद् बोधयितुं समीचीना एका
समीचीनः एकः स्थलविशेषः प्रदर्श्यते। अहं हस्ते अङ्गुलीयकं धृतवान् अस्मि इति चिन्तयन्तु। कदाचित् अङ्गुलीयकं निष्कासयन् अस्मि, तत्काले करेंट गतम्। रात्रिकाले अङ्गुलीयकं निष्कासयन् आसम्, सुवर्णाङ्गुलीयकं तत्, तस्य बहु मौल्यं किं धनम्, अत्यधिकं धनं वर्तते, किन्तु करेंट गतम्। इदानीं तद् अङ्गुलीयकं पतितम् इति स्थितिः। करेंट नास्ति, प्रकाशः नास्ति, चक्षुषा मया अङ्गुलीयकं द्रष्टुं न शक्यते। तर्हि किं क्रियताम् इत्युक्ते अधः उपविश्य हस्तेन सर्वत्र भूमेः स्पर्शनं करोमि, सर्वत्र भूमेः स्पर्शनं करोमि। सम्यक् इदं मया किमर्थं क्रियमाणमस्ति इत्युक्ते चक्षुषा तु मया इदानीम् अङ्गुलीयकम् अपि ज्ञातुं न शक्यते, अङ्गुलीयकस्य अभावोऽपि ज्ञातुं न शक्यते। यतोहि यदि स्यात् उपलभ्येत इति तत्र वक्तुं न शक्यते खलु। आलोको नास्ति, विषयं विषयाधीनं च विना सर्वा सामग्री अस्ति वा? नास्ति। अतः चक्षुषा तु मया तत्र अङ्गुलीयकं वा तदभावो वा ज्ञातुं न शक्यते। तर्हि किं कर्तव्यं? स्पृष्ट्वा ज्ञातव्यम्। अतः अहं भूमेः स्पर्शं कुर्वन् अस्मि। अहं बहुत्र स्पर्शनं कृतवान्, मया तु अङ्गुलीयकं न लब्धम्। इदानीं मम सन्देहो वर्तते। कः सन्देहः? मया सर्वांशेन भूमेः स्पर्शनं कृतं न वा इति मम सन्देहो वर्तते। तर्हि अयं योग्यता सन्देहः। तर्हि योग्यता सन्देहः अस्ति चेत् अभावोऽपि सन्दिग्धो भवति। तर्हि अहं निश्चयेन वक्तुं न शक्नोमि अत्र नास्ति अङ्गुलीयकम् इति वक्तुं न शक्नोमि। किमर्थं? योग्यता सन्देहो वर्तते इति कृत्वा अभावे अपि सन्देहः एव भवति इति एकम्। द्वितीयं पश्यन्तु, अहं केषुचित् भूप्रदेशेषु एव हस्तस्पर्शनं कृतवान्, किन्तु मम भ्रमः, मया तु सर्वांशेन स्पृष्टमस्ति इति भ्रमो जातः चेत् अत्र अङ्गुलीयकं नास्ति इति अहं निश्चयं करोमि, अयं निश्चयः भ्रमात्मको भविष्यति। योग्यता भ्रमः अस्ति चेत् तज्जन्यं, योग्यता भ्रमजन्यं यत् अभावज्ञानं तदपि भ्रमात्मकं भवति। इदानीं पश्यन्तु, अङ्गुलीयकं तत्रैव पतितं भवति, यतोहि पूर्वं प्रकाशः आसीत्, अहम् अङ्गुलीयकं निष्कासयन् आसम्, तत्काले करेंट गतं, तद् अङ्गुलीयकं कुत्रचित् पतितम्। इदानीं तस्मिन्नेव प्रकोष्ठे वर्तते, अहं सर्वत्र स्पृष्ट्वा पश्यामि, किन्तु किं जातम् इत्युक्ते मम तत्र भ्रमो जातः, मया सर्वांशेन स्पृष्टं खलु, न लभ्यते इति योग्यता भ्रमो जातः। तर्हि अत्र नास्ति इति अहं निश्चयं करोमि। तर्हि अयं निश्चयः भ्रमात्मकः स्याद् वा? न, अवश्यं भ्रमात्मकः स्यात्। तर्हि योग्यता भ्रमात् जायमानम् अभावज्ञानं भ्रमात्मकं भवति। एवमेव यदि मया बहुत्र स्पर्शः कृतः किन्तु सर्वांशेन भूतलं स्पृष्टं न वा इति मम यदि सन्देहो वर्तते, तर्हि अस्य अर्थः कः? योग्यता सन्देहः वर्तते इत्यर्थः। योग्यता सन्देहजन्यं यत् अभावज्ञानं तदपि सन्देहात्मकम्। इदानीं मम सन्देहः एव, अङ्गुलीयकमत्र अस्ति न वा इति सन्देहः अनुवर्तते इत्याशयः। सम्यक्। तर्हि योग्यता ज्ञानम् अभावज्ञानं प्रति सहकारी कारणम्। तत्रापि योग्यता विषयकं प्रमात्मकं ज्ञानम् अस्ति चेदेव अभावविषयकं ज्ञानं प्रमात्मकं भविष्यति। योग्यता सन्देहः वर्तते चेत् अभावे अपि सन्देहो भवति, योग्यता भ्रमः वर्तते चेत् अभावज्ञानम् अपि भ्रमात्मकं भवति इत्येतत् उदाहरणपुरस्सरं ग्रन्थकारैः निरूपितं वर्तते। तदेतदुदाहरणं श्लोकैः कैश्चित् निरूपितमस्ति। पश्यन्तु। योग्यत्वावगमार्थं हि सूक्ष्मार्थाभाववेदने सूक्ष्मबोधकनेत्रांशु सम्पातार्थं प्रयत्यते। योग्यत्वस्य च सन्देहे विपर्यासेऽथवा सति अभावेऽपि हि सन्देहो भ्रमो वा अस्त्येव तद्यथा। योग्यत्वस्य सन्देहे अभावेऽपि सन्देहः अस्त्येव। योग्यत्वस्य विपर्यासे इत्युक्ते भ्रमे योग्यत्वम् अस्ति इति मया निश्चितं, तदानीम् अभावेऽपि भ्रमः, अभावविषयकं ज्ञानमपि भ्रमात्मकम् एव भवति। तद्यथा। उदाहरणं, तमसि भ्रष्टम् अन्विष्यन् कराभ्याम् अङ्गुलीयकम्। अङ्गुलीयकं भ्रष्टं वर्तते। तमसि इत्युक्ते यत्र अन्धकारः वर्तते तादृशे स्थले।
तर्हि कराभ्याम् अन्विषति इत्युक्ते स्पृष्ट्वा स्पृष्ट्वा पश्यति, द्रष्टुं तु न शक्यते, तमसि खलु पतितं वर्तते। तमसि भ्रष्टम् अङ्गुलीयकं कराभ्याम् अन्विष्यन् सर्व उर्वी स्पर्श संदेहात् अभावे अपि एति संशयम्। उर्वी इत्युक्ते पृथिवी, सर्वा उर्वी मया स्पृष्टा न वा इति यदि संदेहो वर्तते तर्हि अभावेपि संदेहो स्यात्, संदेहः स्यात् इत्युक्ते अत्र अभावः अस्ति न वा इति मया निश्चयेन वक्तुं न शक्यते। यतोहि मया सर्वांशेन स्पृष्ट्वा अवगतमस्ति वा, मया सर्वांशेन स्पृष्टम् इति मम निश्चयात्मकं ज्ञानमस्ति वा, नास्ति। तर्हि कदाचित् एवमपि स्यात् खलु, मया यत्र स्पृष्टं तत्र तु नासीत्, अन्यत्र तु स्यात् इति संदेहः भवितुम् अर्हति। सर्व उर्वी स्पर्श संदेहात् अभावेत्येति संशयम्। तथैव सर्वतः अस्पर्शे मत्वा सर्वाभिमर्शनम्। इदं किमित्युक्ते सर्वतः स्पर्शं न कृतवान् अस्ति, किन्तु अस्य अभिमानः इत्युक्ते भ्रमः। मया सर्वं स्पृष्टं, सर्वाभिमर्शनं मत्वा, सर्वतः अस्पर्शे, सर्वांशेन स्पर्शो न कृतः, किन्तु सर्वाभिमर्शनं मत्वा मया सर्वांशेन उर्वी स्पृष्टा अस्ति इति यस्य योग्यत्वभ्रमो जातः। तदानीं किं, सत एव अङ्गुलीयस्य अपि अभावं बुध्यते भ्रमात्। वस्तुतः अङ्गुलीयकं सत् वर्तते, तत्र अस्ति तत्र, किन्तु तथापि अत्र नास्ति इति भ्रमात् बुध्यते। योग्यता भ्रमात् जायमानम् अभावज्ञानं भ्रमात्मकं, योग्यता संदेहवशात् जायमानम् अभावज्ञानं संशयात्मकम् इति स्थितिः। तस्मात् योग्यत्व निर्णयः अत्र सहकारी। सर्वदापि अभावः ज्ञातव्यः चेत् अनुपलम्भः अस्ति चेत् पर्याप्तं न। अनुपलम्भः स्वरूपेण कारणमस्तु, किन्तु योग्यत्वं तु ज्ञातव्यम्। अतः योग्यतावगमार्थम् अस्माभिः प्रयासः क्रियते। दृष्ट्वा उच्यताम् इति किमर्थम् उच्यते? पश्यन्तु, मीमांसकाः अपि इदं वदन्ति। किं वदन्ति? इदानीं कश्चित् मां पृच्छति तत्र घटो अस्ति वा इति। मीमांसकाभिमानी अहं किम् अत्र उपविश्य घटः न उपलभ्यते तस्मात् नास्ति इति वक्तुं शक्नोमि वा? न। योग्यतावगमार्थं मया तत्र गत्वा द्रष्टव्यम्। इदानीम् अभावः द्रष्टुं न शक्यते, किन्तु घटं तदधीन सन्निकर्षादिकं विना सकला सामग्री अस्ति इति ज्ञातव्यं खलु। योग्यता निर्णयः कर्तव्यः, तदर्थं प्रयासः क्रियते। अतः इतस्ततः सूक्ष्मेक्षिकया दृष्ट्वा तथापि नोपलभ्यते तर्हि नास्ति इति निर्णयः क्रियते। तस्मात् योग्यत्व निर्णयः अत्र सहकारी इति एतावत्पर्यन्तं प्रक्रिया उक्ता। इतः परम् अनुपलम्भस्य द्वैविध्यम् उच्यते। पश्यन्तु, अनुपलम्भस्तु द्विविधः, प्रमाणाभावरूपः स्मरणाभावरूपश्च। सरलः विचारः अस्ति। अनुपलम्भः नाम ज्ञानाभावः, अनुपलब्धिः नाम ज्ञानाभावः इत्युक्तं किल। तर्हि ज्ञानं द्विविधम् अस्ति, अनुभवः स्मृतिः। तर्हि ज्ञानाभावोऽपि द्विविधः, अनुभव अभावः स्मरणाभावः। अनुभव अभावः प्रमाणाभाव पदेन अत्र विवक्षितः अस्ति। अनुपलम्भस्तु द्विविधः, प्रमाणाभावरूपः स्मरणाभावरूपश्च इति। इदानीं पश्यन्तु, तर्हि प्रमात्मकानि ज्ञानानि कति सन्ति? पञ्च सन्ति किल। प्रत्यक्षज्ञानम्, अनुमितिः, उपमितिः, शाब्दबोधः, अर्थापत्तिः। ते इमानि ज्ञानानि। एतेषां ज्ञानानाम् अभावः अनुपलब्धिप्रमाणं भवति। तदेव किञ्चित् उदाहरणद्वयम् उच्यते। अनुमित्यभावरूपं यत् अनुपलब्धिप्रमाणं तस्य दृष्टान्तः ईषत् क्लिष्टः वर्तते। तदपि अद्य इदानीं समयानुसारं पश्यामः। इदानीं किञ्चित् एकं निरूप्य अद्य समापयितुं शक्यते इति भावयामि। अनुपलम्भस्तु द्विविधः, प्रमाणाभावरूपः स्मरणाभावरूपश्च। तत्र प्रत्यक्ष प्रमाण अभावरूपात् अनुपलम्भात् घटाद्यभावत् ज्ञानमुक्तम्। इदम् एतावत्पर्यन्तं तदेव निरूपितम्। घटविषयक प्रत्यक्ष ज्ञानं नासीत्, घटोपलम्भः नासीत् इत्युक्ते घटविषयक प्रत्यक्ष ज्ञान अभावः खलु। तर्हि इदानीं घटविषयक प्रत्यक्ष ज्ञान अभावः अनुपलब्धिप्रमाणम्। अनेन प्रमाणेन किं का प्रमा जायते, किं प्रमीयते इत्युक्ते घटाभावः प्रमीयते।
घट विषयक प्रत्यक्ष ज्ञान अभाव रूप अनुपलब्धि प्रमाणेन घटाभावः प्रमीयते इत्येतत्तु एतावत्पर्यन्तं विस्तरेण उक्तं वर्तते। तत्रैव तार्किकाणां भ्रमः अस्ति। प्रत्यक्ष ज्ञान अभावः अस्ति, तस्मात् घटाभावः ज्ञायते, अतः तेषां तत्र प्रत्यक्षत्वभ्रमः इति स्थितिः। इदम् अपि अद्यैव किञ्चित् वक्तुम् इच्छामि। अनुपलब्धि प्रमाणेन अभाव विषयकं ज्ञानं जायते। इदं ज्ञानं प्रत्यक्ष ज्ञानं न इति सम्यक् ज्ञातव्यम्। अनुपलब्धि प्रमाणेन जायमानं ज्ञानं प्रत्यक्ष ज्ञानम् इति अस्माभिः वेदांत परिभाषादि ग्रंथेषु पठितं स्यात्। तत्तु परिभाषाकाराणां मतम् अथवा वेदान्तिनां मतम् इति स्वीक्रियताम्। शुद्धमीमांसकानां मते, भाट्टमीमांसकानां मते अभाव प्रमाणेन अभाव विषयकं यज्ञानं जायते तज्ज्ञानं परोक्ष ज्ञानम् अपरोक्ष ज्ञानं न इति सम्यक् जानन्तु। अग्रे ग्रन्थे अयं विचारः आगच्छति। तत्र वेदांत परिभाषाकारैः धर्मराज अध्वरीन्द्रैः विषयगत प्रत्यक्षत्व प्रयोजकं तादृशं निरुक्तं वर्तते यद्वशा तत्र अभावेपि प्रत्यक्षत्वम् आयाति। अतः तैः उक्तम् अनुपलब्धि प्रमाणेनापि जायमानं ज्ञानं प्रत्यक्ष ज्ञानमेव इति तैः उक्तं। किन्तु तत् वेदान्तिनां मतम् अथवा परिभाषाकाराणां मतम् इति स्वीकर्तुं शक्यते। ये शुद्धं भाट्टमतम् अनुसरन्ति तेषां मते अनुपलब्धि प्रमाणेन अभाव विषयकं यद् ज्ञानं जायते तत् अपरोक्ष ज्ञानं न किन्तु परोक्ष ज्ञानमेव। अभावं साक्षात् करोमि इति अनुव्यवसायः तत्र न वक्तव्यः। इन्द्रियस्य अन्यत् कृत्यं वर्तते। इन्द्रियस्य कुत्र उपयोगः इति अस्माभिः निरूप्यते। अभावेन सह तु सन्निकर्षोऽपि नास्ति, अभावज्ञानजनकत्वम् अपि नास्ति इति अचिरादेव ग्रन्थकारैः निरूप्यते। इदं साक्षात् ग्रन्थे एतादृशं वाक्यं नास्ति इति कृत्वा अहम् आदौ उक्तवान्। केचन अत्रत्याः उपस्थिताः छात्राः वेदान्तिनः सन्ति, वेदान्त परिभाषादिकं पठन्ति, अतः तेषां कदाचित् अयं भ्रमः स्यात्। अनुपलब्धि प्रमाणेन यत् ज्ञानं जायते तत् प्रत्यक्ष ज्ञानमेव किल इत्युक्ते प्रमाणानि षट् प्रमास्तु पञ्चैव इति परिभाषायाम् अस्ति। किन्तु मीमांसकानां मते तथा न। अभाव विषयक ज्ञानं प्रत्यक्ष ज्ञानं न किन्तु परोक्ष ज्ञानमेव इति मीमांसकानां मतमस्ति। तर्हि प्रमाणानि अपि षट् सन्ति, प्रमाः अपि षट् वर्तन्ते इति तु ज्ञातव्यम्। पश्यन्तु, अनुपलम्भस्तु द्विविधः, प्रमाणाभावरूपः स्मरणाभावरूपश्च। तत्र प्रत्यक्ष प्रमाणाभावरूप अनुपलम्भात् घटाद्यभावज्ञानमुक्तम्। एवं अनुमानगम्य अर्थानाम् अभावग्रहणे योग्य अनुमान अनुदयः बोधको द्रष्टव्यः। यथा रूपदर्शन बोधकस्य चेष्टालिंगक अनुमानस्य अनुत्पत्तिः उलूकस्य दिवा रूपदर्शनाभावं बोधयति इत्युक्तं मनोरथमिश्रैः। एवं अन्यप्रमाणेष्वपि इति। इतः परं यः भागः अस्ति अस्य वाक्यस्य इतः परं विद्यमानस्य भागस्य च विचारं श्वः वयं कुर्मः। अद्य यथाशक्ति पङ्क्तिसमन्वयं कर्तुम् अहं प्रयत्नं कृतवान्। यदि भवतां प्रश्नाः स्युः तर्हि अवश्यं प्रष्टुम् अर्हन्ति इति विनिवेद्य विरमामि। समापयामि। सन्ति। अस्तु अस्तु। आचार्यमतपाथोधौ बालानपि निनीशतां, भीमतां कोऽपि गोपालपोतः पोत इवास्तु नः।